सूर्याष्टकम् आदिदेव नमस्तुभ्यम् आदिदेव नमस्तुभ्यम् प्रसीद मम भास्कर प्रसीद मम भास्कर दिवाकर नमस्तुभ्यम् दिवाकर नमस्तुभ्यम् प्रभाकर नमोस्तुते प्रभाकर नमोस्तुते सप्ताश्वरथमारूढम् सप्ताश्वरथमारूढम् प्रचंडम् कश्यपात्मजम् प्रचंडम् कश्यपात्मजम् श्वेतपद्मधरम् देवम् श्वेतपद्मधरम् देवम् तम् सूर्यम् प्रणमाम्यहम् तम् सूर्यम् प्रणमाम्यहम् लोहितम् रथमारूढम् लोहितम् रथमारूढम् सर्वलोकपितामहम् सर्वलोकपितामहम् सर्वपापहरं देवं सर्वपापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहं त्रैगुण्यञ्च महाशूरं त्रैगुण्यञ्च महाशूरं ब्रह्मविष्णुमहेश्वरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं महापापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहं ब्रह्मितं तेजसां पुञ्जं ब्रह्मितं तेजसां पुञ्जं वायुमाकाशमेव च वायुमाकाशमेव च प्रभुं च सर्वलोकानां प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहं बन्धूकपुष्पसङ्काशं बन्धूकपुष्पसङ्काशं हारकुण्डलशोभितं हारकुण्डलशोभितं एकचक्रधरं देवं एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहं विश्वेशं विश्वकर्तारं विश्वेशं विश्वकर्तारं महातेजः प्रदीपनं महातेजः प्रदीपनं महापापहरं देवं महापापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगतां नाथं तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं ज्ञानविज्ञानमोक्षदं सर्वपापहरं देवं सर्वपापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं प्रणमाम्यहं टुगेदर आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोस्तुते सप्ताश्वरथमारूढं प्रचंडं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं सर्वपापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुण्यञ्च महाशूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं ब्रह्मितं तेजसां पुञ्जं वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं बन्धूकपुष्पसङ्काशं हारकुण्डलशोभितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं विश्वेशं विश्वकर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं सर्वपापहरं देवं तं सूर्यं प्रणमाम्यहम्।